अथ नवमोऽध्यायः। अहं क्रतुरहं यज्ञः। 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 स्वधाहमहमौषधम्। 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 अहं क्रतुरहं यज्ञः। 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 स्वधाहमहमौषधम्। मन्त्रोऽहमहमेवाज्य। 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 महमग्निरहं हुतम्। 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 मन्त्रोऽहमहमेवाज्य। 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 महमग्निरहं हुतम्। अहं क्रतुरहं यज्ञः। स्वधाहमहमौषधम्। मन्त्रोऽहमहमेवाज्य। महमग्निरहं हुतम्। अहं क्रतुरहं यज्ञः। स्वधाहमहमौषधम्। मन्त्रोऽहमहमेवाज्य। महमग्निरहं हुतम्। अहं क्रतुरहं यज्ञः स्वधाहमहमौषधम्। मन्त्रोऽहमहमेवाज्य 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 महमग्निरहं हुतम्। पिताहमस्य जगतो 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 पिताहमस्य जगतो। माता धाता पितामहः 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 माता धाता पितामहः। पिताहमस्य जगतो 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 माता धाता पितामहः। वेद्यं पवित्रमोंकार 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 वेद्यं पवित्रमोंकार। ऋक्सामयजुरेव च ऋक्सामयजुरेव च ऋक्सामयजुरेव च। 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 वेद्यं पवित्रमोङ्कार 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 ऋक्सामयजुरेव च। पिताहमस्य जगतो माता धाता पितामहः। वेद्यं पवित्रमोङ्कार ऋक्सामयजुरेव च। पिताहमस्य जगतो माता धाता पितामहः। वेद्यं पवित्रमोङ्कार ऋक्सामयजुरेव च। पिताहमस्य जगतो माता धाता पितामहः। वेद्यं पवित्रमोङ्कार ऋक्सामयजुरेव च। पिताहमस्य जगतो माता धाता पितामहः। वेद्यं पवित्रमोङ्कार ऋक्सामयजुरेव च। पिताहमस्य जगतो माता धाता पितामहः। वेद्यं पवित्रमोङ्कार ऋक्सामयजुरेव च। पिताहमस्य जगतो माता धाता पितामहः। वेद्यं पवित्रमोङ्कार ऋक्सामयजुरेव च। पिताहमस्य जगतो माता धाता पितामहः। वेद्यं पवित्रमोङ्कार ऋक्सामयजुरेव च। पिताहमस्य जगतो माता धाता पितामहः। वेद्यं पवित्रमोङ्कार ऋक्सामयजुरेव च। पिताहमस्य जगतो माता धाता पितामहः। वेद्यं पवित्रमोङ्कार ऋक्सामयजुरेव च। पिताहमस्य जगतो माता धाता पितामहः। वेद्यं पवित्रमोङ्कार ऋक्सामयजुरेव च। गतिर्भर्ता प्रभुः साक्षी। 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 निवासः शरणं सुहृत्। निवासः शरणं सुहृत्। निवासः शरणं सुहृत्। निवासः। शरणं सुहृत्। निवासः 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 शरणं सुहृत्। गतिर्भर्ता प्रभुः साक्षी। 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 निवासः शरणं सुहृत्। प्रभवः प्रलयस्थानं। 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 निधानं बीजमव्ययम्। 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 प्रभवः प्रलयस्थानं। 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 निधानं बीजमव्ययम्। गतिर्भर्ता प्रभुः साक्षी। निवासः शरणं सुहृत्। प्रभवः प्रलयस्थानं। निधानं बीजमव्ययम्। गतिर्भर्ता प्रभुः साक्षी। निवासः शरणं सुहृत्। प्रभवः प्रलयस्थानं। निधानं बीजमव्ययम्। गतिर्भर्ता प्रभुः साक्षी। निवासः शरणं सुहृत्। प्रभवः प्रलयस्थानं। निधानं बीजमव्ययम्। गतिर्भर्ता प्रभुः साक्षी। निवासः शरणं सुहृत्। प्रभवः प्रलयस्थानं। निधानं बीजमव्ययम्। गतिर्भर्ता प्रभुः साक्षी। निवासः शरणं सुहृत्। प्रभवः प्रलयस्थानं निधानं बीजमव्ययम्। गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत्। प्रभवः प्रलयस्थानं निधानं बीजमव्ययम्। गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत्। प्रभवः प्रलयस्थानं निधानं बीजमव्ययम्। गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत्। प्रभवः प्रलयस्थानं निधानं बीजमव्ययम्। गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत्। प्रभवः प्रलयस्थानं निधानं बीजमव्ययम्। गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत्। प्रभवः प्रलयस्थानं निधानं बीजमव्ययम्। तपाम्यहमहं वर्षं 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 निगृह्णाम्युत्सृजामि च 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 तपाम्यहमहं वर्षं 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 निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च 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 सदसच्चाहमर्जुन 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 सदसच्चाहमर्जुन। सदसच्चाहमर्जुन। अमृतं चैव मृत्युश्च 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 सदसच्चाहमर्जुन। तपाम्यहमहं वर्षं निगृह्णाम्युत्सृजामि च। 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 अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन। त्रैविद्या मां सोमपाः पूतपापा। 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 यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते। यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते। यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ति। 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 त्रैविद्या मां सोमपाः पूतपापा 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 यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ति। ते पुण्यमासाद्य सुरेन्द्रलोक। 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 मश्नन्ति दिव्यान् दिवि देवभोगान्। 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 ते पुण्यमासाद्य सुरेन्द्रलोक। मश्नन्ति दिव्यान् दिवि देवभोगान्। ते पुण्यमासाद्य सुरेन्द्रलोक। मश्नन्ति दिव्यान्। दिवि देवभोगान्। ते पुण्यमासाद्य सुरेन्द्रलोकमश्नन्ति दिव्यान् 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 दिवि देवभोगान्। त्रैविद्या मां सोमपाः पूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते। ते पुण्यमासाद्य सुरेन्द्रलोकमश्नन्ति दिव्यान् दिवि देवभोगान्। त्रैविद्या मां सोमपाः पूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते। ते पुण्यमासाद्य सुरेन्द्रलोकमश्नन्ति दिव्यान् दिवि देवभोगान्। त्रैविद्या मां सोमपाः पूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते। ते पुण्यमासाद्य सुरेन्द्रलोकमश्नन्ति दिव्यान् दिवि देवभोगान्। त्रैविद्या मां सोमपाः पूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते। ते पुण्यमासाद्य सुरेन्द्रलोकमश्नन्ति दिव्यान् दिवि देवभोगान्। त्रैविद्या मां सोमपाः पूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते। ते पुण्यमासाद्य सुरेन्द्रलोकमश्नन्ति दिव्यान् दिवि देवभोगान्। त्रैविद्या मां सोमपाः पूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते। ते पुण्यमासाद्य सुरेन्द्रलोकमश्नन्ति दिव्यान् दिवि देवभोगान्। त्रैविद्या मां सोमपाः पूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते। ते पुण्यमासाद्य सुरेन्द्रलोकमश्नन्ति दिव्यान् दिवि देवभोगान्। त्रैविद्या मां सोमपाः पूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते। ते पुण्यमासाद्य सुरेन्द्रलोकमश्नन्ति दिव्यान् दिवि देवभोगान्। त्रैविद्या मां सोमपाः पूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते। ते पुण्यमासाद्य सुरेन्द्रलोकमश्नन्ति दिव्यान् दिवि देवभोगान्। त्रैविद्या मां सोमपाः पूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ति। ते पुण्यमासाद्य सुरेन्द्रलोकमश्नन्ति दिव्यान् दिवि देवभोगान्। अहं क्रतुरहं यज्ञः स्वधाहमहमौषधम् मन्त्रोऽहमहमेवाज्यमहमग्निरहं हुतम्। पिताहमस्य जगतो माता धाता पितामहः। वेद्यं पवित्रमोङ्कार ऋक्सामयजुरेव च। गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत्। प्रभवः प्रलयस्थानं निधानं बीजमव्ययम्। तपाम्यहमहं वर्षं निगृह्णाम्युत्सृजामि च। अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन। त्रैविद्या मां सोमपाः पूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ति। ते पुण्यमासाद्य सुरेन्द्रलोकमश्नन्ति दिव्यान् दिवि देवभोगान्। अहं क्रतुरहं यज्ञः स्वधाहमहमौषधम् मन्त्रोऽहमहमेवाज्यमहमग्निरहं हुतम्। पिताहमस्य जगतो माता धाता पितामहः। वेद्यं पवित्रमोङ्कार ऋक्सामयजुरेव च। गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत्। प्रभवः प्रलयस्थानं निधानं बीजमव्ययम्। तपाम्यहमहं वर्षं निगृह्णाम्युत्सृजामि च। अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन। त्रैविद्या मां सोमपाः पूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ति। ते पुण्यमासाद्य सुरेन्द्रलोकमश्नन्ति दिव्यान् दिवि देवभोगान्।